सिंहकारकब्राह्मणपुत्राणां कथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। वरं बुद्धिर्न सा विद्या विद्याया बुद्धिरुत्तमा। बुद्धिहीना विनश्यन्ति यथा ते सिंहकारकाः। कस्मिंश्चित् अधिष्ठाने चत्वारो ब्राह्मणपुत्राः परस्परं मित्रभावम् उपगताः वसन्ति स्म। तेषां त्रयः शास्त्रपारङ्गताः परन्तु बुद्धिरहिताः। एकस्तु बुद्धिमान् केवलं शास्त्रपराङ्मुखः। अथ तैः कदाचित् मन्त्रितं, को गुणो विद्यायाः येन देशान्तरं गत्वा भूपतीन् परितोष्य अर्थोपार्जना न क्रियते तत्पूर्वदेशं गच्छामः। तथानुष्ठिते किञ्चित् मार्गं गत्वा तेषां ज्येष्ठतरः प्राह, अहो अस्माकमेकः चतुर्थः मूढः केवलं बुद्धिमान्। विद्यां विना बुद्ध्या राज्ञः दानप्राप्तिः न लभ्यते। अतः अस्मै स्वोपार्जितं न दास्यामः। तद्गच्छतु गृहं। ततः द्वितीयः उक्तवान्, भोः सुबुद्धे, गच्छ त्वं स्वगृहे यतस्ते विद्या नास्ति। ततः तृतीयः उक्तवान्, अहो न युज्यते एवं कर्तुं। बाल्यादेव वयम् एकत्र क्रीडिताः। एषः उपार्जितवित्तस्य समभागी भविष्यति। उक्तञ्च अयं निजः परो वेति गणनां लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। तदा गच्छतु एषोऽपि। तथानुष्ठिते मार्गाश्रितैः तैः अटव्यां कतिचित् अस्थीनि दृष्टानि। तदा एकः उक्तवान्, अहो अद्य विद्यायाः परीक्षा भवतु। एतानि मृतप्राणिनः अस्थीनि विद्याप्रभावेण जीवनसहितानि कुर्मः। अहम् अस्थिसञ्चयं करोमि। तेन अस्थिसञ्चयः कृतः। द्वितीयेन चर्ममांसरुधिरं संयोजितं। तृतीयोऽपि यावत् जीवनं सञ्चारयति तावत् सुबुद्धिना निषिद्धः। भोः तिष्ठतु भवान्, एषः सिंहो निष्पद्यते। यद्येनं सजीवं करिष्यति तर्हि सर्वानपि व्यापादयिष्यति। ततः तृतीयः उक्तवान्, धिङ्मूर्ख, नाहं विद्यायाः विफलतां करोमि। ततः सुबुद्धिः अवदत्, तर्हि यावदहं वृक्षमारोहामि तावद् मुहूर्तं तिष्ठतु। तथानुष्ठिते यावत् सिंहः सजीवः कृतः तावत् ते त्रयोऽपि सिंहेन व्यापादिताः। सः च पुनः वृक्षादवतीर्य गृहं गतः। धन्यवादः। नमस्ते, मम नाम भानवी। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां मूर्खपण्डितचतुष्टयकथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। अपि शास्त्रेषु कुशलाः लोकाचारविवर्जिताः सर्वे ते हास्यतां यान्ति यथा ते मूर्खपण्डिताः। कस्मिंश्चित् अधिष्ठाने चत्वारो ब्राह्मणाः परस्परं मित्रत्वम् आपन्नाः वसन्ति स्म। बालाभावे तेषां मतिरजायत। भोः, देशान्तरं गत्वा विद्यायाः उपार्जनं क्रियते इति। अथ अन्यस्मिन् दिवसे ब्राह्मणाः विद्योपार्जनार्थं कान्यकुब्जे गताः। तत्र च विद्यामठे गत्वा पठन्ति। 12 शाब्दान् पठित्वा विद्याकुशलाः ते सर्वे सञ्जाताः। ततस्तैः उक्तं, वयं सर्वविद्यापारङ्गताः तदुपाध्यायं सन्तोष्य स्वदेशे गच्छामः। एवं मन्त्रयित्वा ब्राह्मणाः उपाध्यायं सन्तोष्य अनुज्ञां लब्ध्वा पुस्तकानि नीत्वा प्रचलिताः। यावत् किञ्चिन्मार्गं यान्ति तावत् 2 पन्थानौ समायातौ दृष्ट्वा उपविष्टाः सर्वे। तत्रैकः प्रोवाच, केन मार्गेण गच्छामः? एतस्मिन् समये तस्मिन् पत्तने कश्चित् वणिक्पुत्रः मृतः। तस्य दाहाय महाजनः गतोऽभूत्। ततः तेषां मध्यात् एकेन पुस्तकम् अवलोकितं। महाजनो येन गतः स पन्थाः इति। तन्महाजनमार्गेण गच्छामः। अथ ते पण्डिताः यावत् महाजनैः सह यान्ति तावत् कश्चित् रासभः तत्र श्मशाने दृष्टः।
द्वितीयेन पुस्तकम् उद्घाट्य अवलोकितम्। उत्सवे व्यसने प्राप्ते दुर्भिक्षे शत्रुसङ्कटे राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः। तदहो अयमस्मदीयः बान्धवः। ततः कश्चित् तस्य ग्रीवायं लगति, कोऽपि पादौ प्रक्षालयति। अथ यावत् ते दिशाम् अवलोकनं कुर्वन्ति तावत् कश्चित् उष्ट्रः दृष्टः। तावत् तृतीयेन पुस्तकम् उद्घाट्य अवलोकितम्। धर्मस्य त्वरिता गतिः, तन्नूनमेष धर्मस्तावत्। चतुर्थेनोक्तम्, इष्टं धर्मेण योजयेत्, तद्बान्धवः अयम् अस्माकं धर्मेण नियोज्यताम्। अथ तैश्च रासभः उष्ट्रग्रीवायां बद्धः। तत्तु केनचित् तत्स्वामिनः रजकस्याग्रे कथितम्। श्रुत्वा च यावत् रजकः तेषां मूर्खपण्डितानां प्रहारकरणाय समायातः तावत् ते प्रनष्टाः। ततः यावत् किञ्चित् अग्रे मार्गं यान्ति तावत् काचिन्नदी समासादिता। तस्याः जलमध्ये पलाशपत्रम् आयान्तं दृष्ट्वा एकेन पण्डितेनोक्तम्, आगमिष्यति यत्पत्रं तदस्मान् तारयिष्यति। एतत् कथयित्वा तत्पत्रस्य उपरि पतितः यावन्नद्या नीयते तावत् तम् अवलोक्य अन्येन पण्डितेन केशान्तं गृहीत्वा उक्तम्, सर्वनाशे समुत्पन्ने अर्धं त्यजति पण्डितः, अर्धेन कुरुते कार्यं सर्वनाशो हि दुस्सहः। इत्युक्त्वा तस्य शिरश्छेदो विहितः। अथ तैश्च पश्चात् गत्वा कश्चित् ग्राम आसादितः। तेऽपि ग्रामीणैः निमन्त्रिताः पृथक् पृथक् गृहेषु नीताः। तत एकस्य सूत्रिका घृतखण्डसंयुक्ता भोजने दत्ता। ततो विचिन्त्य पण्डितेनोक्तम्, दीर्घसूत्रो विनश्यति। एवमुक्त्वा भोजनं परित्यज्य गतः। द्वितीयस्य मण्डकाः दत्ताः। तेनोक्तम्, अतिविस्तारविस्तीर्णं तद्भवेन्न चिरायुषं। स च भोजनं त्यक्त्वा गतः। तृतीयस्य वटिकाभोजनं दत्तं। तेनोक्तं, छिद्रेषु अनर्था बहुलीभवन्ति। एवं ते त्रयोऽपि पण्डिताः क्षुत्क्षामकण्ठाः लोकैः हास्यमानाः स्वदेशं गताः। धन्यवादः। नमस्ते, मम नाम भानवी। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां मत्स्यमण्डूककथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। शतबुद्धिः शिरस्थोऽयं लम्बते च सहस्रधीः, एकबुद्धिरहं भद्रे क्रीडामि विमले जले। कस्मिंश्चित् जलाशये शतबुद्धिः सहस्रबुद्धिश्च द्वौ मत्स्यौ वसतः स्म। तयोः एकबुद्धिर्नाम मण्डूकः मित्रमासीत्। ते त्रयोऽपि तीरे किञ्चित् कालं सुभाषितगोष्ठीसुखमनुभूय भूयोऽपि सलिलं प्रविशन्ति स्म। अथ कदाचित् अस्तमानवेलायां तत्र जालहस्ताः धीवराः आगताः। जलाशयं दृष्ट्वा ते मिथः प्रोचुः, बहुमत्स्योऽयं स्वल्पसलिलश्च ह्रदः। तत्प्रभाते अत्र आगमिष्यामः। तत् श्रुत्वा मत्स्याः विषण्णवदनाः मिथः मन्त्रं चक्रुः। मण्डूक आह, भोः शतबुद्धे सहस्रबुद्धे, श्रुतं धीवरोक्तं भवता, तत् किमत्र युज्यते कर्तुं? पलायनम् अवष्टम्भो वा? तत् श्रुत्वा सहस्रबुद्धिः आह, भो मित्र मा भैषीः, यतः वचनमात्रादेव भयं न कार्यम्। उक्तञ्च सर्पाणां च खलानां च सर्वेषां दुष्टचेतसाम् अभिप्राया न सिद्ध्यन्ति, तेनेदं वर्तते जगत्। यदि ते आगमिष्यन्ति तर्हि बुद्धिप्रभावेण त्वाम् आत्मसहितं रक्षयिष्यामि, यतः अनेकां सलिलगतिचर्यामहं जानामि।
तत् श्रुत्वा शतबुद्धिराह भोः युक्तमुक्तं भवता सहस्रबुद्धिरेव भवान् अथवा साध्विदमुच्यते न यत्रास्ति गतिर्वायोः रश्मीनां च विवस्वतः तत्रापि प्रविशत्याशु बुद्धिर्बुद्धिमतां सदा अतः वचनश्रवणमात्रादपि जन्मस्थानं त्यक्तुं न शक्यते तन्न कदाचिदपि गन्तव्यम् अहं त्वां बुद्धिप्रभावेण रक्षयिष्यामि मण्डूक आह भद्रौ मम तावदेकैव बुद्धिः पलायनपरा तदहमन्यं जलाशयम् अद्यैव सभार्यः यास्यामि एवमुक्त्वा स मण्डूकः रात्रौ एव अन्यजलाशयं गतः धीवरैः प्रभाते आगत्य मत्स्यकूर्ममण्डूककर्कटादयः जलचराः गृहीताः शतबुद्धिसहस्रबुद्धि सभार्यौ गतिविशेषविज्ञानैः कुटिलचारेण चिरमात्मानं रक्षन्तौ अपि जाले पतितौ व्यापादितौ च अथ अपराह्णसमये प्रहृष्टाः धीवराः स्वगृहं प्रति प्रस्थिताः एकेन शतबुद्धिः स्कन्धे कृतः सहस्रबुद्धिः प्रलम्बमानो नीयते तौ तथा नीयमानौ दृष्ट्वा मण्डूकः पत्नीमवदत् शतबुद्धिः शिरस्थोऽयं लम्बते च सहस्रधीः एकबुद्धिरहं भद्रे क्रीडामि विमले जले धन्यवादः नमस्ते मम नाम श्रीपतिः अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां गीतपररासभशृगालकथां कथयामि कथायाः परिचयश्लोकः एवमस्ति साधुमातुलगीतेन मया प्रोक्तोऽपि न स्थितः अपूर्वोऽयं मणिर्बद्धः सम्प्राप्तं गीतलक्षणं कस्मिंश्चित् अधिष्ठाने उद्धतो नाम गर्दभः वसति स्म स सदैव रजकगृहे भारोद्वहनं कृत्वा रात्रौ स्वेच्छया पर्यटति ततः प्रत्यूषे बन्धनभयात् स्वयमेव रजकगृहम् आगच्छति अथ तस्य रात्रौ क्षेत्राणि पर्यटतः कदाचित् शृगालेन सह मैत्री सञ्जाता सः शरीरस्थूलत्वात् वृत्तिभङ्गं कृत्वा कर्कटिकाक्षेत्रे शृगालसहितः प्रविशति एवं तौ यथेच्छया चिर्भटिकाभक्षणं कृत्वा प्रत्यहं प्रत्यूषे स्वस्थानं रजतः अथ कदाचित् तेन मधोद्धतेन रासभेन क्षेत्रमध्यस्थितेन शृगालः अभिहितः भो भगिनी सुता पश्य पश्य अतीव निर्मला रजनी तदहं गीतं गायामि तत् कथया केन रागेण गायामि सा आह मामा किमनेन वृथानर्थकार्येण चौरकर्म प्रवृत्तौ आवाम् अतः आवाभ्यां मौनेन स्थातव्यम् उक्तञ्च कासयुक्तश्चेच्चौर्यं निद्रालुश्चेत् सपुंसलीं जिह्वालौल्यं रुजाक्रान्तो जीवितं योऽत्र वाञ्छति अपरं त्वदीयं गीतं न मधुरस्वरं शङ्खशब्दानुकारं दूरादपि श्रूयते तदत्र क्षेत्रे रक्षापुरुषाः सुप्ताः सन्ति ते उत्थाय वधं बन्धनं वा करिष्यन्ति तद्भक्षे तावत् अमृतमयी क्षीर्भटीः तत् श्रुत्वा रासभः आह भोः वनाश्रयत्वात् त्वं गीतरथं न वेत्सि तेनैतद्ब्रवीषि शृगाला आह मामा अस्त्येतत् परं न वेत्सि तं गीतं केवलम् उन्नदसि तत् किं तेन स्वार्थभ्रंशकेन रासभः आह दिग्धिङ्मूर्ख किमहं न जानामि गीतं माम् अनभिघ्नं वदन् निवारयसि शृगाला आह मामा यद्येवं तदहं क्षेत्रद्वारस्थितः क्षेत्रपालम् अवलोकयामि त्वं स्वेच्छया गीतं कुरु तथानुष्ठिते रासभरटनमाकर्ण्य क्षेत्रपालः लघुडप्रहारैः तं ताडयित्वा कुलूखलं तस्य गले बद्ध्वा प्रसुप्तः रासभोऽपि स्वजातिस्वभावात् गतवेदनः क्षणेन उत्थितवान् उक्तञ्च
सारमेयस्य चाश्वस्य रासभस्य विशेषतः मुहूर्तात् परतो न स्यात् प्रहारजनिता व्यथा। ततः रासभः उलूखलमादाय पलायितुमारब्धः। शृगालः तं दृष्ट्वा सस्मितमाह। साधु मातुलगीतेन मया प्रोक्तोऽपि न स्थितः अपूर्वोऽयं मणिर्बद्धः सम्प्राप्तं गीतलक्षणं। धन्यवादः। नमस्ते। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां मन्थरककौलिककथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। यस्य नास्ति स्वयं प्रज्ञा मित्रोक्तं न करोति यः स एव निधनं याति यथा मन्थरकौलिकः। कस्मिंश्चित् अधिष्ठाने मन्थरको नाम कौलिकः वसति स्म। कदाचित् पटकर्माणि कुर्वतः तस्य सर्वपटकर्मकाष्ठानि भग्नानि। ततः स कुठारमादाय वने काष्ठार्थं गतः। सः वने यावत् भ्रमति तावत् तत्र शिंशपावृक्षं दृष्टवान्। ततश्चिन्तितवान्, महानयं वृक्षो दृश्यते, तदनेन कर्तितेन प्रभूतानि पटकर्मोपकरणानि भविष्यन्ति इत्यवधार्य तस्योपरि कुठारम् उत्क्षिप्तवान्। तत्र वृक्षे कश्चित् व्यन्तरः समाश्रित आसीत्। अथ तेनोक्तं, भोः मदाश्रयोऽयं पादपः सर्वथा रक्षणीयः, यतोऽहमत्र महासौख्येन तिष्ठामि। कौलिका आह, भोः किमहं करोमि? दारुसामग्रीं विना मे कुटुम्बकदम्बं बुभुक्षया पीड्यते। तस्माद् अन्यत्र शीघ्रं गम्यताम्, अहमेनं कर्तयिष्यामि। व्यन्तरा आह, भोः तुष्टस्तवाहं, तत्प्रार्थ्यताम् अभीष्टं किञ्चित्, रक्ष एनं पादपम्। कौलिका आह, यद्येवं तदहं स्वगृहं गत्वा स्वमित्रं स्वभार्याञ्च पृष्ट्वा आगमिष्यामि, ततस्त्वया देयम्। तथानुष्ठिते कौलिकः स्वगृहं प्रति निवृत्तः। यावदग्रे गच्छति तावत् ग्रामप्रवेशे निजसुहृदं नापितमपश्यत्। आह च, अहो मित्रा, मम कश्चित् व्यन्तरः सिद्धः, तत् कथय, किं प्रार्थये? नापिता आह, भद्रा, यद्येवं तद्राज्यं प्रार्थयस्व, येन त्वं राजा भवसि, अहञ्च त्वन्मन्त्री, द्वावपि इह सुखमनुभूय परलोकसुखम् अनुभवावः। उक्तञ्च राजा दानपरो नित्यमिह कीर्तिमवाप्य च तत्प्रभावात् पुनः स्वर्गे स्पर्धते त्रिदशैः सह। कौलिका आह, अस्त्येतत्, परं गृहिणीं पृच्छामि। स आह, भद्रा, शास्त्रविरुद्धमेतत् यत् स्त्रिया सह मन्त्रः, यतस्ताः स्वल्पमतयः भवन्ति। उक्तञ्च यत्र स्त्री यत्र कितवो बालो यत्र प्रशासिता तद्गृहं क्षयमायाति भार्गवो हीदमब्रवीत्। कौलिका आह, तथापि प्रष्टव्या सा मया, यतः पतिव्रता सा। अपरं तामपृष्ट्वा अहं न किञ्चित् करोमि। एवमभिधाय सत्वरं गत्वा तामुवाच, प्रिये, अद्य अस्माकं कश्चित् व्यन्तरः सिद्धः, सः वाञ्छितं प्रयच्छति, तदहं त्वां प्रष्टुमागतः, तत् कथय, किं प्रार्थये? मम मित्रं नापितः राज्यं प्रार्थयस्व इति वदति। सा आह, आर्यपुत्र, कामतिः नापितानां तन्न कार्यं तद्वचः। उक्तञ्च चारणैर्बन्दिभिर्नीचैर्नापितैर्बालकैरपि न मन्त्रं मतिमान् कुर्यात् सार्धं भिक्षुभिरेव च। अपरं महती क्लेशपरम्परा एषा राज्यस्थितिः। सन्धिविग्रहयानासनसंश्रयद्वैधीभावादिभिः कदाचित् पुरुषस्य सुखं न प्रयच्छतीति। कौलिका आह, सत्यमुक्तं भवत्या, तत् कथय, किं प्रार्थये? साह, त्वम् आत्मनः अन्यत् बाहुयुगलं द्वितीयं शिरश्च याचस्व, येन पटद्वयं सम्पादयसि पुरतः पृष्ठतश्च। एकस्य मूल्येन गृहे यथा पूर्वं व्ययं सम्पादयिष्यसि, द्वितीयस्य मूल्येन विशेषकृत्यानि करिष्यसि। एवं सौख्येन स्वजातिमध्ये श्लाघ्यमानस्य कालो यास्यति। सोऽपि तदा कर्ण्य प्रहृष्टः प्राह, साधु पतिव्रते, साधु, युक्तमुक्तं भवत्या, तदेवं करिष्यामि, एष मे निश्चयः।
ततोऽसौ गत्वा व्यन्तरं प्रार्थितवान्, भोः यदि ममेप्सितं प्रयच्छसि तद्देहि मे द्वितीयं बाहुयुगलं शिरश्च। एवमभिहिते तत्क्षणादेव द्विशिरश्चतुर्बाहुश्च सञ्जातः। ततः हृष्टमनाः यावत् गृहमागच्छति तावत् राक्षसोऽयमिति मन्यमानैः लोकैः लगुडपाषाणप्रहारैः ताडितः मृतश्च। धन्यवादः। नमस्ते, मम नाम अदितिः। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां सोमशर्मपितृकथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। अनागतवतीं चिन्ताम् असम्भाव्यां करोति यः स एव पाण्डुरश्येते सोमशर्मपिता यथा। कस्मिंश्चित् नगरे स्वभावकृपणः नाम ब्राह्मणः वसति स्म। तेन भिक्षार्जितैः भुक्तशेषैः सक्तुभिः कलशः सम्पूरितः। तं घटं नागदन्ते अवलम्ब्य तस्य अधः मञ्चं स्थापयित्वा सततं घटमेव पश्यन् कदाचित् रात्रौ सुप्तः चिन्तितवान् यत् घटः सक्तुभिः परिपूर्णः। यदि दुर्भिक्षं भवति अनेन शतरूप्यकाणि प्राप्स्यन्ते। तैः मया अजाद्वयं ग्रहीतव्यम्। 6 मासानन्तरं ताभ्यां यूथं भविष्यति। ततः अजाभिः प्रभूतागा ग्रहीष्यामि। गोभिर्महिषीः, महिषीभिर्वडवाः, वडवाप्रसवतः प्रभूताः अश्वाः भविष्यन्ति। तेषां विक्रयात् प्रभूतं सुवर्णं भविष्यति। सुवर्णेन चतुश्शालं गृहं सम्पत्स्यते। ततः कश्चित् ब्राह्मणः मम गृहमागत्य प्राप्तवयस्कां रूपवतीं कन्यां दास्यति। तत्सकाशात् पुत्रो मे भविष्यति। तस्याहं सोमशर्मेति नाम करिष्यामि। यदा सः जानुभ्यां चलनयोग्यः भविष्यति तदा अहम् अश्वशालायाम् उपविश्य पठन् भविष्यामि। अत्रान्तरे सोमशर्मा मां दृष्ट्वा मातुः उत्सङ्गात् अवतीर्य अश्वखुराणां समीपतः मत्समीपम् आगमिष्यति। ततोऽहं कोपाविष्टः पत्नीं वदिष्यामि, गृहाण तावत् बालकं। सापि गृहकार्येषु व्यग्रा मम वचनं न श्रोष्यति। ततोऽहं समुत्थाय तां पादप्रहारेण ताडयिष्यामि। एवं चिन्तामग्नः सः साक्षात् तथा पादप्रहारं कृतवान् यथा घटः भग्नः अभवत्। तदा सक्तुभिः सह पाण्डुवर्णं प्राप्तवान्। धन्यवादः। नमस्ते, मम नाम अदितिः। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां वानरविडम्बितचन्द्रभूपतिकथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। यो लौल्यात् कुरुते कर्म न चोदर्कमवेक्षते विडम्बनामवाप्नोति स यथा चन्द्रभूपतिः। कस्मिंश्चित् नगरे चन्द्रो नाम भूपतिः वसति स्म। तस्य पुत्राः वानरक्रीडारताः वानरयूथं नित्यमेव भोजनादिभिः पुष्टिं नयन्ति स्म। अथ वानरयूथाधिपः औशनसबार्हस्पत्यचाणक्यमतवित् तदनुष्ठाता च। अथ तस्मिन् राजगृहे लघुकुमारवाहनयोग्यं मेषयूथमस्ति। तन्मध्यात् एकः जिह्वालौल्यात् अहर्निशं निःशङ्कं महानसे प्रविश्य यत् पश्यति तत्सर्वं भक्षयति। ते च सूपकाराः यत्किञ्चित् काष्ठं मृण्मयं भाजनं ताम्रपात्रं वा पश्यन्ति तेन आशु ताडयन्ति। वानरयूथाधिपः तद्दृष्ट्वा व्यचिन्तयत्, मेषसूपकारकलहोऽयं वानराणां क्षयाय भविष्यति।
यतः अन्नरसस्वादलम्पटोऽयं मेषः महाकोपाश्च सूपकाराः यथासन्नवस्तुना प्रहरन्ति। तद्यदि वस्तुनः अभावात् कदाचित् उल्मुखेन ताडयिष्यन्ति तदा ऊर्णाप्रचुरः मेषः वह्निना प्रज्वलिष्यति। तद्दह्यमानः समीपवर्तिन्याम् अश्वकुट्यां प्रवेक्ष्यति। सापि तृणबाहुल्यात् प्रज्वलिष्यति। ततः अश्वाः वह्निदाहम् अवाप्स्यन्ति। शालिहोत्रेण पुनरेतदुक्तं यत् वानरमेधसा अश्वानां वह्निदाहदोषः प्रशाम्यति। तन्नूनमेतेन भाव्यम्। अत्र एषः निश्चयः। एवं निश्चित्य सर्वान् वानरान् आहूय रहसि प्रोवाच। मेषेण सूपकाराणां कलहो यत्र जायते स भविष्यत्य संदिग्धं वानराणां क्षयावहः। तस्मात् स्यात् कलहो यत्र गृहे नित्यमकारणः तद्गृहं जीवितं वाञ्छन् दूरतः परिवर्जयेत्। अथ एतत् राजगृहं सन्त्यज्य वनं गच्छामः। तस्य अश्रद्धेयं वचनं श्रुत्वा मदोद्धाताः वानराः प्रहस्य प्रोचुः। भोः, भवतः वृद्धभावात् बुद्धिवैकल्यं सञ्जातं येन एतद् ब्रवीषि। न वयं राजपुत्रैः स्वहस्तदत्तान् नानाविधान् भक्ष्यविशेषान् परित्यज्य तत्र अटव्यां कषायकटुतिक्तक्षाररूक्षफलानि भक्षयिष्यामः। तच्छ्रुत्वा सः प्रोवाच। रे मूर्खाः, यूयम् एतस्य सुखस्य परिणामं न जानीथ। तदाहं कुलक्षयं स्वयं नावलोकयिष्यामि। साम्प्रतं वनं गच्छामि। उक्तञ्च मित्रं व्यसनसम्प्राप्तं स्वस्थानं परपीडितं धन्यास्ते येन पश्यन्ति देशभङ्गं कुलक्षयम्। एवम् अभिधाय सर्वान् तान् परित्यज्य स यूथाधिपः अटव्यां गतः। अथ तस्मिन् गते अन्यस्मिन् अहनि सः मेषः महानसे प्रविष्टः। यावत् सूपकारेण नान्यत् किञ्चित् समासादितं तावत् अर्धज्वलितकाष्ठेन ताडितः। जाज्वल्यमानशरीरः सः शब्दायमानः अश्वकुट्यां प्रविष्टः। तत्र तृणप्राचुर्ययुक्तायां क्षितौ तस्य प्रलुठतः सर्वत्रापि वह्निज्वालाः तथा समुत्थिताः यथा केचिदश्वाः स्फुटितलोचनाः पञ्चत्वं गताः। केचित् बन्धनानि त्रोटयित्वा अर्धदग्धशरीराः इतश्चेतश्च रेषमाणाः धावमानाः सर्वमपि जनसमूहम् आकुलीचक्रुः। अत्रान्तरे राजा सविषादः शालिहोत्रज्ञान् वैद्यान् आहूय प्रोवाच। भोः, प्रोच्यतामत्र अश्वानां कश्चित् दाहोपशमनोपायः। ते प्रोचुः। देव, प्रोक्तमत्र विषये भगवता शालिहोत्रेण यत् कपीनां मेधसा दोषो वह्निदाहसमुद्भवः अश्वानां नाशमभ्येति तमः सूर्योदये यथा तत्क्रियताम् एतच्चिकित्सितं द्राक्। सोऽपि तदाकर्ण्य समस्तवानरवधम् आदिष्टवान्। किं बहुना सर्वेऽपि ते वानराः व्यापादिताः। अथ सः वानराधिपः स्वकुलक्षयं ज्ञात्वा परं विषादमुपगतः। आहारं त्यक्त्वा वनाद्वनं पर्यटति। अचिन्तयच्च कथमहं तस्य नृपस्य अपकारं करोमि। उक्तञ्च मर्शयेद्धर्षणां योऽत्र वंशजां परनिर्मितां भयाद्वा यदि वा कामात् सज्ञेयः पुरुषाधमः।
अथ तेन भ्रमता पद्मिनीषण्डमण्डितं सरः समासादितं। यावत् सूक्ष्मदृष्ट्या अवलोकयति तावत् वनचरमनुष्याणां पदपङ्क्तिप्रवेशः अस्ति, न निष्क्रमणं। ततश्चिन्तितं, नूनमत्र जलान्ते दुष्टग्राहेण भाव्यं, तत्पद्मिनीनालम् आदाय दूरस्थः जलं पिबामि। तथानुष्ठिते तन्मध्यात् राक्षसः निष्क्रम्य रत्नमालाविभूषितकण्ठः तमुवाच, भोः, अत्र यः सलिले प्रवेशं करोति स मे भक्ष्यः। तन्नास्ति त्वत्समः अन्यः धूर्ततरः यः पानीयम् अनेन विधिना पिबति। ततस्तुष्टोऽहं, प्रार्थयस्व हृदयवाञ्छितम्। कपिराह, अस्ति मे केनचित् भूपतिना सह वैरं। यद्येनां रत्नमालां मे प्रयच्छसि तत्सपरिवारमपि तं भूपतिं वाक्प्रपञ्चेन लोभयित्वा अत्र सरसि प्रवेशयामि। सोऽपि तस्य श्रद्धेयं वचः श्रुत्वा रत्नमालां दत्त्वा प्राह, भो मित्र, यत्समुचितं भवति तत्कर्तव्यम्। वानरोऽपि रत्नमालाविभूषितकण्ठः वृक्षप्रासादेषु परिभ्रमन् जनैः दृष्टः पृष्टः च। भो यूथप, भवान् इयन्तं कालं कुत्र स्थितः? भवता रत्नमाला कुत्र लब्धा? वानरः प्राह, अस्ति कुत्रचित् अरण्ये गुप्ततरं महत्सरः, धनदनिर्मितं। तत्र सूर्ये अर्धोदिते रविवारे यः कश्चित् निमज्जति सः धनदप्रासादात् रत्नमालाविभूषितकण्ठः निस्सरति। अथ राजा तदाकर्ण्य वानरमाहूय अपृच्छत्, भो यूथाधिप, किं सत्यमेतत्? कपिराह, स्वामिन्, सत्यमेतत्। तद्यदि रत्नमालया प्रयोजनं तन्मया सह कमपि प्रेषय, येन दर्शयामि। तच्छ्रुत्वा नृपतिराह, यद्येवं तदहं सपरिजनः स्वयमेष्यामि, येन प्रभूताः रत्नमालाः सम्पद्यन्ते। तथानुष्ठिते भूपतिना सह रत्नमालालोभेन सर्वे कलत्रभृत्याः प्रस्थिताः। अतः तत्सरः समासाद्य वानरः प्रत्यूषसमये राजानम् उवाच, देव, सर्वोऽपि जनः एकदा एव प्रविशतु। त्वया पुनर्मया सह प्रवेष्टव्यं, येन पूर्वदृष्टस्थानम् आसाद्य प्रभूताः ते रत्नमालाः दर्शयामि। अथ प्रविष्टाः ते लोकाः सर्वे भक्षिताः तेन। तेषु चिरायमाणेषु राजा वानरमाह, भो यूथाधिप, किमिति चिरायते मे जनः? तच्छ्रुत्वा वानरः सत्वरं वृक्षमारुह्य राजानम् उवाच, भो दुष्टनरपते, अन्तः सलिलस्थितेन राक्षसेन भक्षितः ते परिजनः। साधितं मया कुलक्षयजं वैरं, तद्गम्यतां, त्वं स्वामीति मत्वा नात्र प्रवेशितः। कृते प्रतिकृतं कुर्याद्धिंसिते प्रतिहिंसितं, न तत्र दोषं पश्यामि यो दुष्टे दुष्टमाचरेत्। तत्त्वया मम कुलक्षयः कृतः, मया पुनस्तव। तदाकर्ण्य राजा कोपाविष्टः पदातिः एकाकी यथायातमार्गेण निष्क्रान्तः। अथ तस्मिन् भूपतौ गते राक्षसः तृप्तः जलात् निष्क्रम्य सानन्दम् इदमाह, हतः शत्रुः कृतं मित्रं रत्नमाला नहारिता, नालेन पिबता तोयं भवता साधुवानर। धन्यवादः। नमस्ते। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां विकालराक्षसवानरकथां कथयामि।
कथायाः परिचयश्लोकः एवमस्ति। यादृशी वदनच्छाया दृश्यते तव वानर विकालेन गृहीतोऽसि यः परैति स जीवति। कस्मिंश्चित् नगरे भद्रसेनो नाम राजा वसति स्म। तस्य सर्वलक्षणसम्पन्ना रत्नवती नाम कन्यास्ति। तां कश्चित् राक्षसः अपहर्तुम् इच्छति। रात्रौ आगत्य उपभुङ्क्ते, परं कृतरक्षाविधानां तां हर्तुं न शक्नोति। सापि तत्समये राक्षसस्य संसर्गजनिताम् अवस्थां कम्पादिभिः अनुभवति। एवं गच्छति काले कदाचित् स राक्षसः मध्यनिशायां गृहकोणे स्थितः। सापि राजकन्या स्वसखीम् उवाच, सखी, पश्य एष विकालः नित्यमेव मां पीडयति, अस्ति कश्चित् दुरात्मनः निवारणोपायः? तच्छ्रुत्वा राक्षसः व्यचिन्तयत्, नूनं यथाहं तथान्योऽपि कश्चित् विकालनामा अस्याः हरणाय नित्यमेव आगच्छति, परं सोऽपि एनां हर्तुं न शक्नोति। तत्तावत् अश्वरूपं कृत्वा अश्वमध्यगतः निरीक्षयामि, किं स्वरूपः सः, किं प्रभावश्चेति। एवं राक्षसः अश्वरूपं कृत्वा अश्वानां मध्ये तिष्ठति। तथानुष्ठिते निशीथसमये राजगृहे कश्चित् अश्वचौरः प्रविष्टः। स च तं राक्षसम् अश्वतममिति विज्ञाय अधिरूढः। अत्रान्तरे राक्षसश्चिन्तयामास, नूनमेष विकालनामा राक्षसः मां चौरं मत्वा कोपात् निहन्तुमागतः, तत् किं करोमि? एवं चिन्तयन् सोऽपि तेन खलीनं मुखे निधाय कषाघातेन ताडितः। अथासौ भयत्रस्तमनाः प्रधावितुम् आरब्धः। चौरोऽपि दूरं गत्वा खलीनाकर्षणेन तं स्थिरं कर्तुम् आरब्धवान्। स तु केवलं वेगाद् वेगतरं गच्छति। अथ चौरश्चिन्तयामास, अहो, नैवं विधा वाजिनः भवन्ति अगणितखलीनाः, तन्नूनम् एषः अश्वरूपराक्षसः। तद्यदि किञ्चित् पांसुलं भूमिदेशम् अवलोकयामि तदात्मानं तत्र पातयामि, नान्यथा मे जीवितव्यमस्ति। एवं चिन्तयतः इष्टदेवतां स्मरतस्तस्य सोऽश्वः वटवृक्षस्य तले निष्क्रान्तः। चौरोऽपि वटशाखामासाद्य तत्रैव विलग्नः। ततो द्वावपि तौ पृथग्भूतौ परमानन्दभाजौ जीवितविषये लब्धप्रत्याशौ सम्पन्नौ। अथ तत्र वटे कश्चित् राक्षससुहृद्वानरः स्थित आसीत्। तेन राक्षसं त्रस्तमवलोक्य व्याहृतं, भो मित्र, किमेवं मिथ्याभयेन पलायनं करोति? त्वद्भक्ष्यः अयं मानुषः, भक्ष्यताम्। सोऽपि वानरवचनं श्रुत्वा स्वरूपमाधाय शङ्कितमनाः स्खलितगतिः निवृत्तः। चौरोऽपि तं वानराहूतं ज्ञात्वा कोपात् तस्य लाङ्गूलं मुखे निधाय चर्वितवान्। वानरोऽपि तं राक्षसादपि अधिकं मन्यमानः भयात् न किञ्चिदुक्तवान्, केवलं व्यथार्तो निमीलितनयनः तिष्ठति। राक्षसोऽपि तं तथाभूतमवलोक्य श्लोकमेनम् अपठत्, यादृशी वदनच्छाया दृश्यते तव वानरा विकालेन गृहीतोऽसि यः परैति स जीवति इत्युक्त्वा प्रणष्टश्च। धन्यवादः। नमस्ते, मम नाम भानवी। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां राक्षसगृहीतब्राह्मणकथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। पृच्छकेन सदा भाव्यं पुरुषेण विजानता राक्षसेन्द्रगृहीतोऽपि प्रश्नान्मुक्तो द्विजः पुरा। कस्मिंश्चित् वनप्रदेशे चण्डकर्मा नाम राक्षसः वसति स्म। एकदा सः वने भ्रमन् कञ्चित् ब्राह्मणं दृष्टवान्। तस्य स्कन्धम् आरुह्य सः उवाच, भोः, अग्रे गच्छ। भयान्वितः सः ब्राह्मणः तमादाय प्रस्थितः। अथ तस्य कमलोदरकोमलौ पादौ दृष्ट्वा ब्राह्मणः राक्षसम् अपृच्छत्, भोः, किमर्थं तव पादौ एवं विधौ कोमलौ? राक्षसः अवदत्, भोः, मम किञ्चित् व्रतमस्ति, अहम् आर्द्रपादः भूमिं न स्पृशामि। तत् श्रुत्वा मोक्षोपायं चिन्तयन् ब्राह्मणः सरोवरम् एकं प्राप्तवान्।
ततः राक्षसः अवदत्, भोः, यावदहं स्नानं देवार्चनं च कृत्वा आगच्छामि तावत्पर्यन्तं त्वया अत्रैव स्थातव्यम्, अन्यत्र न गन्तव्यम्। यदा राक्षसः स्नानाय अगच्छत् तदा ब्राह्मणः चिन्तितवान्, पूजानन्तरम् एषः निश्चयेन मां भक्षयिष्यति, तद्द्रुततरं गच्छामि। यावत् पादौ शुष्कौ न भवतः तावतेषः न चलति, अतः मम अनुसरणं न करोति। एवं विचिन्त्य ब्राह्मणः पलायनं कृतवान्, किन्तु राक्षसः व्रतभङ्गभयात् तस्य पृष्ठं न गतः। धन्यवादः। नमस्ते, मम नाम भरतः। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानां त्रिस्तनीकन्याकथां कथयामि। कथायाः परिचयश्लोकः एवमस्ति। अन्धकः कुब्जकश्चैव त्रिस्तनी राजकन्यका त्रयोऽप्यन्यायतः सिद्धाः सम्मुखे कर्मणि स्थिते। अस्ति उत्तरपथे मधुपुरं नाम नगरं। तत्र मधुसेनो नाम राजा बभूव। तस्य कदाचित् विषयसुखमनुभवतः त्रिस्तनी कन्या बभूव। तदा राजा कञ्चुकिनः प्रोवाच, भोः, त्यज्यतामियं त्रिस्तनी गत्वा दूरेरण्ये यथा कश्चिन्न जानाति। कञ्चुकिनः प्रोचुः, महाराज, ज्ञायते यदनिष्टकारिणी त्रिस्तनी कन्या भवति, तथापि ब्राह्मणाः आहूय प्रोष्ठव्याः, येन लोकद्वयं न विरुध्यते। यतः यः सततं परिपृच्छति शृणोति सन्धारयत्यनिशं तस्य दिवाकरकिरणैः नलिनीव विवर्धते बुद्धिः। तथा च पृच्छकेन सदा भाव्यं पुरुषेण विजानता राक्षसेन्द्रगृहीतोऽपि प्रश्नान्मुक्तो द्विजः पुरा। राजा आह, कथमेतत्? ते राक्षसगृहीतब्राह्मणकथां प्रोचुः। कस्मिंश्चित् वनप्रदेशे चण्डकर्मा नाम राक्षसः वसति स्म। एकदा सः वने भ्रमन् कञ्चित् ब्राह्मणं दृष्टवान्। तस्य स्कन्धम् आरुह्य सः उवाच, भोः, अग्रे गच्छ। भयान्वितः सः ब्राह्मणः तमादाय प्रस्थितः। अथ तस्य कमलोदरकोमलौ पादौ दृष्ट्वा ब्राह्मणः राक्षसम् अपृच्छत्, भोः, किमर्थं तव पादौ एवं विधौ कोमलौ? राक्षसः अवदत्, भोः, मम किञ्चित् व्रतमस्ति, अहम् आर्द्रपादः भूमिं न स्पृशामि। तत् श्रुत्वा मोक्षोपायं चिन्तयन् ब्राह्मणः सरोवरम् एकं प्राप्तवान्। ततः राक्षसः अवदत्, भोः, यावदहं स्नानं देवार्चनं च कृत्वा आगच्छामि तावत्पर्यन्तं त्वया अत्रैव स्थातव्यम्, अन्यत्र न गन्तव्यम्। यदा राक्षसः स्नानाय अगच्छत् तदा ब्राह्मणः चिन्तितवान्, पूजानन्तरम् एषः निश्चयेन मां भक्षयिष्यति, तद्द्रुततरं गच्छामि। यावत् पादौ शुष्कौ न भवतः तावतेषः न चलति, अतः मम अनुसरणं न करोति। एवं विचिन्त्य ब्राह्मणः पलायनं कृतवान्, किन्तु राक्षसः व्रतभङ्गभयात् तस्य पृष्ठं न गतः। कञ्चुकिनः प्रोचुः, अतो वयं ब्रूमः पृच्छकेन सदा भाव्यम् इति। अथ राजा द्विजानाहूय प्रोवाच, भो ब्राह्मणाः, त्रिस्तनी मे कन्या समुत्पन्ना, तत्किं तस्याः प्रतिविधानमस्ति? ते प्रोचुः, देव, श्रूयताम्। हीनाङ्गी वाधिकाङ्गी वा या भवेत् कन्यका नृणां, भर्तुः स्यात् सा विनाशाय स्वशीलनिधनाय च। या पुनस्त्रिस्तनी कन्या याति लोचनगोचरं, पितरं नाशयत्येव सादृतन्नात्र संशयः। तस्मात् अस्याः दर्शनं परिहरतु देवः। तथा यदि कश्चित् उद्वाहयति तदेनां तस्मै दत्त्वा देशत्यागेन स नियोजयितव्यः। अथ राजा पटः शब्देन सर्वत्र घोषणाम् आज्ञापयामास।
अहो त्रिस्तनीं राजकन्यां यः कश्चित् उद्वाहयति स सुवर्णलक्षमाप्नोति देशत्यागञ्च। एवं तस्याम् आघोषणायां क्रियमाणायां महान् कालः व्यतीतः, न कश्चित् तां प्रतिगृह्णाति। सापि यौवनोन्मुखी सञ्जाता सुगुप्तस्थानस्थिता यत्नेन रक्ष्यमाणा तिष्ठति। अथ तत्रैव नगरे कश्चित् अन्धः तिष्ठति। तस्य च मन्थरकनाम कुब्जः अग्रेसरो यष्टिग्राही। ताभ्यां तं पटः शब्दम् आकर्ण्य मिथो मन्त्रितं। स्पृश्यतेऽयं पटः, यदि कथमपि दैवात् कन्या लभ्यते सुवर्णप्राप्तिश्च भवति, तदा सुखेन कालो व्रजति। अथ यदि तस्याः दोषतः मृत्युर्भवति, तदा दारिद्र्यक्लेशस्य पर्यन्तः भवति। उक्तञ्च लज्जा स्नेहस्वरमधुरता बुद्धयो यौवनश्रीः कान्ता सङ्गस्वजनममता दुःखः निर्विलासः धर्मशास्त्रं सुरगुरुमतिः शौचमाचारचिन्ता पूर्णे सर्वे जठरपिठरे प्राणिनां सम्भवन्ति। एवमुक्त्वा अन्धेन गत्वा स पटः स्पृष्टः। भोः, अहं तां कन्याम् उद्वाहयामि, यदि राजा मे प्रयच्छति। ततस्तैः राजपुरुषैः गत्वा राज्ञे निवेदितम्। अथ राजादेशात् तैः रक्षापुरुषैः तं नदीतीरे नीत्वा सुवर्णलक्षेण समं विवाहविधिना त्रिस्तनीं तस्मै दत्त्वा जलयाने निधाय सपत्नीकः कुब्जकेन सह देशान्तरं प्रेषितः। विदेशमासाद्य त्रयोऽपि मूल्येन गृहं प्राप्ताः सुखेन कालं नयन्ति स्म। केवलमन्धः पर्यङ्के सुप्तस्तिष्ठति। गृहव्यापारं मन्थरकः करोति। एवं गच्छता कालेन त्रिस्तन्याः कुब्जकेन सह विकृतिः समपद्यत। अथान्येद्युः त्रिस्तनी मन्थरकम् अब्रवीत्, भो सुभगा, यद्येषः अन्धः कथञ्चित् व्यापाद्यते तदावयोः सुखेन कालो याति। तदन्विष्यतां कुत्रचित् विषं, येन अस्मै दत्त्वा सुखिनी भवामि। अन्यदा कुब्जकेन मृतः कृष्णसर्पः प्राप्तः। तं गृहीत्वा गृहमागत्य तामाह, सुभगे, लब्धोऽयं कृष्णसर्पः। तदेनं खण्डशः कृत्वा प्रभूतशुण्ठ्यादिभिः संस्कार्य अस्मै अन्धाय मत्स्यामिषमित्युक्त्वा प्रयच्छ, येन द्राग्विनश्यति, यतः अस्य मत्स्यमांसं सदा प्रियम्। एवमुक्त्वा मन्थरको बहिर्गतः। सापि तथैव कृत्वा तं विकलाक्षं विनयेन उवाच, आर्यपुत्र, तवाभीष्टं मत्स्यमांसं समानीतं, यतस्त्वं सदैव तत्पृच्छसि। ते च मत्स्याः वह्नौ पचनाय तिष्ठन्ति। तद्यावदहं गृहकार्यं करोमि तावत्त्वं दर्वीमादाय क्षणमेकं तान् प्रचालय। हृष्टमनाः सः दर्वीमादाय प्रमथितुमारब्धः। तस्य मत्स्यान् मन्थतः विषगर्भबाष्पेण नीलिपटलं नेत्राभ्याम् अगलत्। अन्धः तं बहुगुणं मन्यमानः विशेषात् नेत्राभ्यां बाष्पग्रहणम् अकरोत्। ततः लब्धदृष्टिजातः यावत् पश्यति तावत् तक्रमध्ये केवलानि कृष्णसर्पखण्डानि अवलोकयति। ततो व्यचिन्तयत्, अहो किमेतत्, मम मत्स्यामिषं कथितमासीत् अनया, एतानि तु कृष्णसर्पखण्डानि। तद्विजानामि सम्यक् त्रिस्तन्याः चेष्टितं। किं मम वधोपायक्रमः कुब्जस्य वा अथवा अन्यस्य कस्यचित्? एवं विचिन्त्य अन्धवत् एव कर्म करोति यथा पुरा। अत्रान्तरे कुब्जः समागत्य निःशङ्कतया आलिङ्गनचुम्बनादिभिः त्रिस्तनीं सेवितुम् आरब्धः। सः अन्धः तमवलोक्य कोपव्याकुलमनाः कुब्जं चरणाभ्यां सङ्गृह्य सामर्थ्यात् स्वमस्तकोपरि भ्रामयित्वा त्रिस्तनीं हृदये व्यताडयत्। अथ कुब्जप्रहारेण तस्याः तृतीयः स्तनः उरसि प्रविष्टः। तथा बलात् मस्तकोपरि भ्रमणेन कुब्जः प्राञ्जलतां गतः। धन्यवादः। नमस्ते, मम नाम भानवी। अहमद्य पञ्चतन्त्रस्य अपरीक्षितकारकतन्त्रे विद्यमानाम् एकोदरपृथग्रीवभारुण्डकथां कथयामि।
कथायाः परिचयश्लोकः एवमस्ति। एकोदराः पृथग्रीवाः अन्योन्यफलभक्षिणः असंहता विनश्यन्ति भारुण्डा इव पक्षिणः। कस्मिंश्चित् सरोवरे भारुण्डः नाम पक्षी एकोदरः पृथग्रीवः वसति स्म। तेन च समुद्रतीरे परिभ्रमता समुद्रतरङ्गैः आनीतम् अमृतसदृशं फलं प्राप्तम्। सोऽपि भक्षयन् इदमाह, अहो बहूनि अमृतप्रायाणि फलानि भक्षितानि मया, परम् अपूर्वः अस्य स्वादः, तत्किं पारिजातहरिचन्दनतरुसम्भवम्। एवं तस्य ब्रुवतः द्वितीयमुखेन अभिहितम्। भोः, यद्येवं तन्ममापि किञ्चित् प्रयच्छ, येन अहमपि जिह्वासौख्यम् अनुभवामि। ततः विहस्य प्रथमवक्त्रेण अभिहितम्। आवयोः एकमेव उदरम्, एका तृप्तिश्च भवति। ततः किं पृथक् भक्षितेन? फलस्य शेषभागं प्रियायै ददामि, सा च तुष्टा भवति। एवमभिधाय तेन शेषं फलं भारुण्ड्याः प्रदत्तम्। तदा स्वाद्य तुष्टा सा तस्य आलिङ्गनचुम्बनादि कृतवती। तद्दिने